श्री नवग्रह मंगल स्तोत्र। भास्वान काश्यप गोत्र जो ऋण रुचि सिंहाधिपोर्कः समीत षट्त्रिस्थो दशमः शुभो गुरु शशि शोणीजमित्रं सदा शुक्रार्कीतुरिपु कलिंग विषये शोग्नीश्वरो देवते मध्ये वरतुल पूर्वदिङ्मुख इनः कुर्यात् सदा मंगलम्। चंद्रः कर्कटराशिपः सितरुचिः स्वच्छोत्रिगोत्रोद्भवो वहनयाशा चतुरस्त्रवारुणमुखस्त्वापः शिवा देवते षट् सप्ताग्नि दशाद्यगः शुभफलो नारीर्बुधार्कप्रियः स्यातां यामुनदेशपर्णसमिधः कुर्यात् सदा मंगलम्। भौमो याम्यमुखस्त्रिकोणनिलयोऽवन्तीश्वरः खादिरः त्विधमो वृश्चिकमेषपोऽस्य सुहृदः सूर्येन्दुजीवः स्मृताः ज्योरिः षट्त्रिणगः शुभोऽथ वसुधा स्कन्दोक्रमाद्देवते भारद्वाजकुलोद्भवः क्षितिसुतः कुर्यात् सदा मंगलम्। सौम्यः पीत उदङ्मुखः समिदपा मार्गोत्रिगोत्रोद्भवो बाणेशान दिशो हितो रविसितो शत्रुः स्मृतः शीतगुः कन्या युग्मपतिर्दशाष्टम चतुः षण्नेत्रगः शोभनो देवौ केशव पूरुषौ मगधपः कुर्यात् सदा मंगलम्। जीवत्वाङ्गिरसः कुबेरवदनो दीर्घाब्धिकोणे स्थितः पीतो स्वत्थ समिच्च सिन्धुविषयः शक्रो विधिर्देवते सूर्येन्दुक्षितिज प्रियो बुधसितो शत्रुधनुर्मीनपः सप्ताङ्कद्विसुते हितः सुरगुरुः कुर्यात् सदा मंगलम्। शुक्रो भार्गवगोत्रजः शितनिभः पूर्वामुखः पञ्चको णस्थोऽस्थोतुलगोपतिः खलु महाराष्ट्रेश औदुम्बरी इन्द्राणी मघवासुरो बुधशनि मित्रे रवीन्दु अरी षट् सप्ताभ्रकुवर्जिते शुभफलः कुर्यात् सदा मंगलम्। मंदः पाशिमुखः शमी समिदथो सौराष्ट्रपः काश्यपो नक्रादिद्वयपो हितो बुधसितो सूर्येन्दुभौमः पराः स्थानं पश्चिमदिक्प्रजापतियमौ देवो धनुस्यासनः षट्त्रिस्थः शुभकृतशमी रविसुतः कुर्यात् सदा मंगलम्। राहुर्बर्बरदेशपः तिमिरभो नैऋत्यशूर्पासनो यः पैठीनसि गोत्रजः खलु समी दूर्वामुखं दक्षिणे कालः प्रत्यधिदेवतास्त्वधिसुरः सौरिचन्द्रस्थितः षट्त्रिस्थः शुभदोर्धकाय उदितः कुर्यात् सदा मंगलम्। केतु जैमिनि गोत्रजः कुशशमित् वायव्यकोणे स्थितः चित्राङ्कध्वजलाञ्छनो हि भगवन् यो दक्षिणाशामुखः ब्रह्मादित्रिदशालयः सुरपतिः सच्चित्रगुप्तः खगः षट्त्रिस्थश्च शुभः पलाशसदृशः कुर्यात् सदा मंगलम्।
इत्येवं ग्रहमङ्गलाष्टकमिदं लोकोपकारप्रदम् पापौघप्रशमं महत्सुखकरं सौभाग्यसंवर्धनम् यः प्रातः शृणुयात् पठेदनुदिनं श्रीकालिदासोचितं स्तोत्रं मङ्गलदायकं परिपठन् प्राप्नोत्यभीष्टं महत्। भास्वान् काश्यप गोत्रजो ऋणरुचिः सिंहाधिपोर्कः समीत् षट्त्रिस्थो दशमः शुभो गुरुशशि शोणीजमित्रं सदा शुक्रार्कीतुरिपु कलिङ्गविषये शोग्नीश्वरो देवते मध्ये वरतुलपूर्वदिङ्मुख इनः कुर्यात् सदा मङ्गलम्। चन्द्रः कर्कटराशिपः सितरुचिः स्वच्छोत्रिगोत्रोद्भवो वहनयाशा चतुरस्त्रवारुणमुखस्त्वापः शिवा देवते षट्सप्ताग्निदशाद्यगः शुभफलो नारीर्बुधार्कप्रियः स्यातां यामुनदेशपर्णसमिधः कुर्यात् सदा मङ्गलम्। भौमो याम्यमुखस्त्रिकोणनिलयो वन्तीश्वरः खादिरः त्विधमो वृश्चिकमेषपोऽस्य सुहृदः सूर्येन्दुजीवः स्मृताः ज्योरिः षट्तृणगः शुभोऽथ वसुधा स्कन्दोक्रमाद्देवते भारद्वाजकुलोद्भवः क्षितिसुतः कुर्यात् सदा मङ्गलम्। सौम्यः पीत उदङ्मुखः समिदपा मार्गोत्रिगोत्रोद्भवो बाणेशान दिशो हितो रविसितो शत्रुः स्मृतः शीतगुः कन्यायुग्मपतिर्दशाष्टमचतुः षण्नेत्रगः शोभनो देवौ केशवपूरुषौ मगधपः कुर्यात् सदा मङ्गलम्। जीवत्वाङ्गिरसः कुबेरवदनो दीर्घाब्धिकोणे स्थितः पीतोऽस्वत्थसमिच्च सिन्धुविषयः शक्रो विधिर्देवते सूर्येन्दुक्षितिजप्रियो बुधसितो शत्रुधनुर्मीनपः सप्ताङ्कद्विसुते हितः सुरगुरुः कुर्यात् सदा मङ्गलम्। शुक्रो भार्गवगोत्रजः शितनिभः पूर्वामुखः पञ्चको णस्थोऽस्थोऽतुलगोपतिः खलु महाराष्ट्रेश औदुम्बरी इन्द्राणी मघवासुर बुधशनि मित्रे रवीन्दु अरी षट्सप्ताभ्रकुवर्जिते शुभफलः कुर्यात् सदा मङ्गलम्। मन्दः पाशिमुखः शमी समिदथो सौराष्ट्रपः काश्यपो नक्रादिद्वयपो हितो बुधसितो सूर्येन्दुभौमः पराः स्थानं पश्चिमदिक्प्रजापतियमौ देवो धनुस्यासनः षट्त्रिस्थः शुभकृतशमी रविसुतः कुर्यात् सदा मङ्गलम्। राहुर्बर्बरदेशपः तिमिरभो नैऋत्यशूर्पासनो यः पैठीनसि गोत्रजः खलु समी दूर्वामुखं दक्षिणे कालः प्रत्यधिदेवतास्त्वधिसुरः सौरिचन्द्रस्थितः षट्त्रिस्थः शुभदोर्धकाय उदितः कुर्यात् सदा
मङ्गलम्। केतु जैमिनि गोत्रजः कुशशमित् वायव्य कोणे स्थितः चित्राङ्काध्वजलाञ्छनो हि भगवन् यो दक्षिणाशामुखः। ब्रह्मादि त्रिदशालयः सुरपतिः सच्चित्रगुप्तः खगः षट्त्रिस्थश्च शुभः पलाशसदृशः कुर्यात् सदा मङ्गलम्। इत्येवं ग्रहमङ्गलाष्टकमिदं लोकोपकारप्रदम् पापौघप्रशमं महत् सुखकरं सौभाग्यसंवर्धनम्। यः प्रातः शृणुयात् पठेदनुदिनं श्रीकालिदासोचितं स्तोत्रं मङ्गलदायकं परिपठन् प्राप्नोत्यभीष्टं महत्। भास्वान् काश्यपगोत्रजो ऋणरुचिः सिंहाधिपोऽर्कः समीत् षट्त्रिस्थो दशमः शुभो गुरुशशि शोणीजमित्रं सदा। शुक्रार्कीतुरिपुकलिङ्गविषये शोग्नीश्वरो देवते मध्ये वर्तुलपूर्वदिङ्मुख इनः कुर्यात् सदा मङ्गलम्। चन्द्रः कर्कटराशिपः सितरुचिः स्वच्छोत्रिगोत्रोद्भवो वहनयाशा चतुरस्त्रवारुणमुखस्त्वापः शिवा देवते। षट्सप्ताग्निदशाद्यगः शुभफलो नारीर्बुधार्कप्रियः स्यातां यामुनदेशपर्णसमिधः कुर्यात् सदा मङ्गलम्। भौमो याम्यमुखस्त्रिकोणनिलयो वन्तीश्वरः खादिरः त्रिधमो वृश्चिकमेषपोऽस्य सुहृदः सूर्येन्दुजीवः स्मृताः। ज्योरिः षट्त्रिणगः शुभोऽथ वसुधा स्कन्दोक्रमाद्देवते भारद्वाजकुलोद्भवः क्षितिसुतः कुर्यात् सदा मङ्गलम्। सौम्यः पीत उदङ्मुखः समिदपा मार्गोत्रिगोत्रोद्भवो बाणेशान दिशो हितो रविसितो शत्रुः स्मृतः शीतगुः। कन्या युग्मपतिर्दशाष्टमचतुः षण्नेत्रगः शोभनो देवौ केशवपूरुषौ मगधपः कुर्यात् सदा मङ्गलम्। जीवत्वाङ्गिरसः कुबेरवदनो दीर्घाब्धिकोणे स्थितः पीतोऽस्वत्थसमिच्च सिन्धुविषयः शक्रो विधिर्देवते। सूर्येन्दुक्षितिजप्रियो बुधसितो शत्रुधनुर्मीनपः सप्ताङ्कद्विसुते हितः सुरगुरुः कुर्यात् सदा मङ्गलम्। शुक्रो भार्गवगोत्रजः शितनिभः पूर्वामुखः पञ्चको णस्थोऽस्थोऽतुलगोपतिः खलु महाराष्ट्रेश औदुम्बरी। इन्द्राणी मघवासुरो बुधशनि मित्रे रवीन्दु अरी। षट्सप्ताभ्रकुवर्जिते शुभफलः कुर्यात् सदा मङ्गलम्। मन्दः पाशिमुखः शमी समिदथो सौराष्ट्रपः काश्यपो नक्रादिद्वयपो हितो बुधसितो सूर्येन्दुभौमः पराः। स्थानं पश्चिमदिक्प्रजापतियमौ देवो धनुस्यासनः। षट्त्रिस्थः शुभकृतशमी रविसुतः कुर्यात् सदा मङ्गलम्। राहुर्बर्बरदेशपः तिमिरभो
नैऋत्य शूर्पासनो यह पैठीनसि गोत्रजः खलु समी दूर्वामुखं दक्षिणे कालः प्रत्यधिदेवतास्त्वधिसुरः सौरिचन्द्रस्थितः षट्त्रिस्थः शुभदोर्धकाय उदितः कुर्यात् सदा मंगलम्। केतु जैमिनि गोत्रजः कुशशमित् वायव्य कोणे स्थितः चित्रांकाध्वजलाञ्छनो हि भगवन् यो दक्षिणाशामुखः ब्रह्मादि त्रिदशालयः सुरपतिः सच्चित्रगुप्तः खगः षट्त्रिस्थश्च शुभः पलाशसदृशः कुर्यात् सदा मंगलम्। इत्येवं ग्रहमङ्गलाष्टकमिदं लोकोपकारप्रदं पापौघप्रशमं महत् सुखकरं सौभाग्यसंवर्धनम्। यः प्रातः शृणुयात् पठेदनुदिनं श्रीकालिदासोचितं स्तोत्रं मङ्गलदायकं परिपठन् प्राप्नोत्यभीष्टं महत्। भास्वान् काश्यप गोत्रजो ऋणरुचिः सिंहाधिपोर्कः समीत् षट्त्रिस्थो दशमः शुभो गुरुशशि शोणीजमित्रं सदा शुक्रार्कीतुरिपु कलिङ्गविषये शोग्नीश्वरो देवते मध्ये वरतुलपूर्वदिङ्मुख इनः कुर्यात् सदा मंगलम्। चन्द्रः कर्कटराशिपः सितरुचिः स्वच्छोत्रिगोत्रोद्भवो वहनयाशा चतुरस्त्रवारुणमुखस्त्वापः शिवा देवते षट्सप्ताग्निदशाद्यगः शुभफलो नारीर्बुधार्कप्रियः स्यातां यामुनदेशपर्णसमिधः कुर्यात् सदा मंगलम्। भौमो याम्यमुखस्त्रिकोणनिलयो वन्तीश्वरः खादिरः त्रिधमो वृश्चिकमेषपोऽस्य सुहृदः सूर्येन्दुजीवः स्मृताः ज्योरिः षट्त्रिणगः शुभोऽथ वसुधा स्कन्दोक्रमाद्देवते भारद्वाजकुलोद्भवः शितिसुतः कुर्यात् सदा मंगलम्। सौम्यः पीत उदङ्मुखः समिदपा मार्गोत्रिगोत्रोद्भवो बाणेशान दिशो हितो रविसितो शत्रुः स्मृतः शीतगुः कन्या युग्मपतिर्दशाष्टमचतुः षण्नेत्रगः शोभनो देवौ केशवपूरुषौ मगधपः कुर्यात् सदा मंगलम्। जीवत्वाङ्गिरसः कुबेरवदनो दीर्घाब्धिकोणे स्थितः पीतोऽस्वत्थसमिच्च सिन्धुविषयः शक्रो विधिर्देवते सूर्येन्दुक्षितिजप्रियो बुधसितो शत्रुधनुर्मीनपः सप्ताङ्कद्विसुते हितः सुरगुरुः कुर्यात् सदा मंगलम्। शुक्रो भार्गवगोत्रजः शितनिभः पूर्वामुखः पञ्चको णस्थोऽस्थोऽतुलगोपतिः खलु महाराष्ट्रेश औदुम्बरी इन्द्राणी मघवासुरो बुधशनि मित्रे रवीन्दु अरी षट्सप्ताभ्रकुवर्जिते शुभफलः कुर्यात् सदा मंगलम्। मन्दः पाशिमुखः शमी समिदथो सौराष्ट्रपः काश्यपो
नक्रादिद्वयपोहितो बुधसितौ सूर्येन्दुभौमः पराः स्थानं पश्चिमदिक्प्रजापतियमौ देवो धनुस्यासनः षट्त्रिस्थः शुभकृतशमीरविसुतः कुर्यात् सदा मङ्गलम् राहुरबरबरदेशपः तिमिरभो नैऋत्यशूर्पासनो यः पैठीनसि गोत्रजः खलु समी दूर्वामुखं दक्षिणे कालः प्रत्यधिदेवतास्त्वधिसुरः सौरिचन्द्रस्थितः षट्त्रिस्थः शुभदोर्धकाय उदितः कुर्यात् सदा मङ्गलम् केतु जैमिनि गोत्रजः कुशशमित वायव्यकोणे स्थितः चित्राङ्कध्वजलाञ्छनो हि भगवन् यो दक्षिणाशामुखः ब्रह्मादित्रिदशालयः सुरपतिः सच्चित्रगुप्तः खगः षट्त्रिस्थश्च शुभः पलाशसदृशः कुर्यात् सदा मङ्गलम् इत्येवं ग्रहमङ्गलाष्टकमिदं लोकोपकारप्रदं पापौघप्रशमं महत् सुखकरं सौभाग्यसंवर्धनं यः प्रातः शृणुयात् पठेदनुदिनं श्रीकालिदासोचितं स्तोत्रं मङ्गलदायकं परिपठन् प्राप्नोत्यभीष्टं महत् भास्वान् काश्यपगोत्रजो ऋणरुचिः सिंहाधिपोऽर्कः समीत् षट्त्रिस्थो दशमः शुभो गुरुशशि शोणीजमित्रं सदा शुक्रार्कीतुरिपुकलिङ्गविषये शोग्नीश्वरो देवते मध्ये वरतुलपूर्वदिङ्मुख इनः कुर्यात् सदा मङ्गलम् चन्द्रः कर्कटराशिपः सितरुचिः स्वच्छोत्रिगोत्रोद्भवो वहनयाशा चतुरस्त्रवारुणमुखस्त्वापः शिवा देवते षट्सप्ताग्निदशाद्यगः शुभफलो नारिर्बुधार्कप्रियः स्यातां यामुनदेशपर्णसमिधः कुर्यात् सदा मङ्गलम् भौमो याम्यमुखस्त्रिकोणनिलयोऽवन्तीश्वरः खादिरः त्रिधमो वृश्चिकमेषपोऽस्य सुहृदः सूर्येन्दुजीवः स्मृताः ज्योरिः षट्त्रिणगः शुभोऽथ वसुधा स्कन्दोक्रमाद्देवते भारद्वाजकुलोद्भवः क्षितिसुतः कुर्यात् सदा मङ्गलम् सौम्यः पीत उदङ्मुखः समिदपा मार्गोत्रिगोत्रोद्भवो बाणेशान दिशो हितो रविसितो शत्रुः स्मृतः शीतगुः कन्या युग्मपतिर्दशाष्टमचतुः षण्नेत्रगः शोभनो देवौ केशवपूरुषौ मगधपः कुर्यात् सदा मङ्गलम् जीवत्वाङ्गिरसः कुबेरवदनो दीर्घाब्धिकोणे स्थितः पीतो स्वत्थसमिच्च सिन्धुविषयः शक्रो विधिर्देवते सूर्येन्दुक्षितिजप्रियो बुधसितो शत्रुधनुर्मीनपः सप्ताङ्कद्विसुते हितः सुरगुरुः कुर्यात् सदा मङ्गलम् शुक्रो भार्गवगोत्रजः शितनिभः पूर्वामुखः पञ्चको णस्थोऽस्थोऽतुलगोपतिः खलु महा
राष्ट्रेश औदुम्बरी इंद्राणी मघवासुर बुध शनि मित्रे रवीन्दु अरी षट सप्ताभ्र कुवर्जिते शुभ फलः कुर्यात् सदा मंगलम् मंदः पाशिमुखः शमी समिदथो सौराष्ट्रपः काश्यपो नक्रादि द्वयपोहितो बुधसितौ सूर्येन्दुभौमः पराः स्थानं पश्चिमदिक् प्रजापतियमौ देवो धनुस्यासनः षट्त्रिस्थः शुभकृत शमी रविसुतः कुर्यात् सदा मंगलम् राहुर्बर्बर देशपः तिमिरभो नैऋत्यशूर्पासनो यः पैठीनसि गोत्रजः खलु समी दूर्वामुखं दक्षिणे कालः प्रत्यधिदेवतास्त्वधिसुरः सौरिचन्द्रस्थितः षट्त्रिस्थः शुभदोर्धकाय उदितः कुर्यात् सदा मंगलम् केतु जैमिनि गोत्रजः कुशशमित् वायव्य कोणे स्थितः चित्रांकध्वजलाञ्छनो हि भगवन् यो दक्षिणाशामुखः ब्रह्मादित्रिदशालयः सुरपतिः सच्चित्रगुप्तः खगः षट्त्रिस्थश्च शुभः पलाशसदृशः कुर्यात् सदा मंगलम् इत्येवं ग्रहमङ्गलाष्टकमिदं लोकोपकारप्रदं पापौघप्रशमं महत् सुखकरं सौभाग्यसंवर्धनम् यः प्रातः शृणुयात् पठेदनुदिनं श्रीकालिदासोचितं स्तोत्रं मङ्गलदायकं परिपठन् प्राप्नोत्यभीष्टं महत् भास्वान् काश्यप गोत्रजो ऋणरुचिः सिंहाधिपोर्कः समीत् षट्त्रिस्थो दशमः शुभो गुरुशशि शोणीजमित्रं सदा शुक्रार्कीतुरिपु कलिङ्गविषये शोग्नीश्वरो देवते मध्ये वर्तुलपूर्वदिङ्मुख इनः कुर्यात् सदा मंगलम् चन्द्रः कर्कटराशिपः सितरुचिः स्वच्छोत्रिगोत्रोद्भवो वहनयाशा चतुरस्त्रवारुणमुखस्त्वापः शिवा देवते षट्सप्ताग्निदशाद्यगः शुभफलो नारीर्बुधार्कप्रियः स्यातां यामुनदेशपर्णसमिधः कुर्यात् सदा मंगलम् भौमो याम्यमुखस्त्रिकोणनिलयो वन्तीश्वरः खादिरः त्विधमो वृश्चिकमेषपोऽस्य सुहृदः सूर्येन्दुजीवः स्मृताः ज्योरिः षट्त्रिणगः शुभोऽथ वसुधा स्कन्दोक्रमाद्देवते भारद्वाजकुलोद्भवः क्षितिसुतः कुर्यात् सदा मंगलम् सौम्यः पीत उदङ्मुखः समिदपा मार्गोत्रिगोत्रोद्भवो बाणेशान दिशो हितो रविसितो शत्रुः स्मृतः शीतगुः कन्या युग्मपतिर्दशाष्टमचतुः षण्नेत्रगः शोभनो देवौ केशवपूरुषौ मगधपः कुर्यात् सदा मंगलम् जीवत्वाङ्गिरसः कुबेरवदनो दीर्घाब्धिकोणे स्थितः पीतोऽस्वत्थसमिच्च सिन्धुविषयः शक्रो विधिर्देवते
सूर्येन्दुक्षितिज प्रियो बुधसितो शत्रुधनुर्मीनपः सप्ताङ्कद्विसुते हितः सुरगुरुः कुर्यात् सदा मङ्गलम् शुक्रो भार्गवगोत्रजः शितनिभः पूर्वामुखः पञ्चको णस्थोऽस्थोऽतुलगोपतिः खलु महाराष्ट्रेश औदुम्बरी इन्द्राणी मघवासुर बुधशनि मित्रे रवीन्दु अरी षट्सप्ताभ्रकुवर्जिते शुभफलः कुर्यात् सदा मङ्गलम् मन्दः पाशिमुखः शमी समिदथो सौराष्ट्रपः काश्यपो नक्रादिद्वयपो हितो बुधसितो सूर्येन्दुभौमः पराः स्थानं पश्चिमदिक्प्रजापतियमौ देवो धनुस्यासनः षट्त्रिस्थः शुभकृतशमी रविसुतः कुर्यात् सदा मङ्गलम् राहुर्बर्बरदेशपः तिमिरभो नैऋत्यशूर्पासनो यः पैठीनसि गोत्रजः खलु समी दूर्वामुखं दक्षिणे कालः प्रत्यधिदेवतास्त्वधिसुरः सौरिचन्द्रस्थितः षट्त्रिस्थः शुभदोर्धकाय उदितः कुर्यात् सदा मङ्गलम् केतु जैमिनि गोत्रजः कुशशमित् वायव्यकोणे स्थितः चित्राङ्कध्वजलाञ्छनो हि भगवन् यो दक्षिणाशामुखः ब्रह्मादित्रिदशालयः सुरपतिः सच्चित्रगुप्तः खगः षट्त्रिस्थश्च शुभः पलाशसदृशः कुर्यात् सदा मङ्गलम् इत्येवं ग्रहमङ्गलाष्टकमिदं लोकोपकारप्रदम् पापौघप्रशमं महत् सुखकरं सौभाग्यसंवर्धनम् यः प्रातः शृणुयात् पठेदनुदिनं श्रीकालिदासोचितं स्तोत्रं मङ्गलदायकं परिपठन् प्राप्नोत्यभीष्टं महत् भास्वान् काश्यपगोत्रजो ऋणरुचिः सिंहाधिपोर्कः समीत् षट्त्रिस्थो दशमः शुभो गुरुशशि शोणीजमित्रं सदा शुक्रार्कीतुरिपु कलिङ्गविषये शोग्नीश्वरो देवते मध्ये वर्तुलपूर्वदिङ्मुख इनः कुर्यात् सदा मङ्गलम् चन्द्रः कर्कटराशिपः सितरुचिः स्वच्छोत्रिगोत्रोद्भवो वहनयाशा चतुरस्त्रवारुणमुखस्त्वापः शिवा देवते षट्सप्ताग्निदशाद्यगः शुभफलो नारीर्बुधार्कप्रियः स्यातां यामुनदेशपर्णसमिधः कुर्यात् सदा मङ्गलम् भौमो याम्यमुखस्त्रिकोणनिलयो वन्तीश्वरः खादिरः द्विधमो वृश्चिकमेषपोऽस्य सुहृदः सूर्येन्दुजीवः स्मृताः ज्योरिः षट्त्रिणगः शुभोऽथ वसुधा स्कन्दोक्रमाद्देवते भारद्वाजकुलोद्भवः क्षितिसुतः कुर्यात् सदा मङ्गलम् सौम्यः पीत उदङ्मुखः समिदपा मार्गोत्रिगोत्रोद्भवो बाणेशान दिशो हितो रविसितो शत्रुः स्मृतः शीतगुः कन्या युग्मपतिर्दशाष्टमचतुः
षणनेत्रगः शोभनो देवौ केशवपूरुषौ मगधपः कुर्यात् सदा मङ्गलम् जीवत्वाङ्गिरसः कुबेरवदनो दीर्घाब्धिकोणे स्थितः पीतोऽस्वत्थसमिच्च सिन्धुविषयः शक्रो विधिर्देवते सूर्येन्दुक्षितिजप्रियो बुधसितो शत्रुधनुर्मीनपः सप्ताङ्कद्विसुते हितः सुरगुरुः कुर्यात् सदा मङ्गलम् शुक्रो भार्गवगोत्रजः शितनिभः पूर्वामुखः पञ्चको णस्थोऽस्थोऽतुलगोपतिः खलु महाराष्ट्रेश औदुम्बरी इन्द्राणी मघवासुर बुधशनि मित्रे रवीन्दु अरी षट्सप्ताभ्रकुवर्जिते शुभफलः कुर्यात् सदा मङ्गलम् मन्दः पाशिमुखः शमी समिदथो सौराष्ट्रपः काश्यपो नक्रादिद्वयपो हितो बुधसितौ सूर्येन्दुभौमः पराः स्थानं पश्चिमदिक्प्रजापतियमौ देवो धनुस्यासनः षट्त्रिस्थः शुभकृतशमी रविसुतः कुर्यात् सदा मङ्गलम् राहुर्बर्बरदेशपः तिमिरभो नैऋत्यशूर्पासनो यः पैठीनसि गोत्रजः खलु समी दूर्वामुखं दक्षिणे कालः प्रत्यधिदेवतास्त्वधिसुरः सौरिचन्द्रस्थितः षट्त्रिस्थः शुभदोर्धकाय उदितः कुर्यात् सदा मङ्गलम् केतु जैमिनि गोत्रजः कुशशमित् वायव्यकोणे स्थितः चित्राङ्कध्वजलाञ्छनो हि भगवन् यो दक्षिणाशामुखः ब्रह्मादित्रिदशालयः सुरपतिः सच्चित्रगुप्तः खगः षट्त्रिस्थश्च शुभः पलाशसदृशः कुर्यात् सदा मङ्गलम् इत्येवं ग्रहमङ्गलाष्टकमिदं लोकोपकारप्रदम् पापौघप्रशमं महत् सुखकरं सौभाग्यसंवर्धनम् यः प्रातः शृणुयात् पठेदनुदिनं श्रीकालिदासोचितं स्तोत्रं मङ्गलदायकं परिपठन् प्राप्नोत्यभीष्टं महत्।